इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नमस्कारः। वैशेषिक सूत्रे कणाद महर्षिणा प्रणीते पंचमं सूत्रम् अस्माभिः दृष्टं। पृथिवी आपः तेजः वायुः आकाशं कालः दिक् आत्मा मनः इति नवद्रव्याणि सन्ति इति यत् सूत्रं प्रतिपादयति। पृथिव्यापः तेजो वायुराकाशं कालो दिगात्मा मन इति द्रव्याणि इति यत् सूत्रं पंचमं सूत्रं तत् अस्माभिः गत कक्षायाम् अस्माभिः प्रतिपादितम्। इदानीं कति गुणाः ते च खे इति प्रतिपादयति षष्ठं सूत्रं तद् इदानीं पठ्यते। रूपरसगन्धस्पर्शाः संख्याः परिमाणानि पृथक्त्वं संयोग विभागौ परत्व अपरत्वे बुद्धयः सुख दुःखे इच्छाद्वेषौ प्रयत्नाश्च गुणाः इति अत्र रूपं रसः गन्धः स्पर्शः संख्या परिमाणानि पृथक्त्वं संयोगः विभागः परत्वम् अपरत्वं बुद्धिः सुखं दुःखं इच्छा द्वेषः प्रयत्नः इति सप्तदश गुणाः अस्मिन् सूत्रे कण्ठतः उक्ताः। इमे च प्रसिद्धाः गुणाः। इतोपि सप्तगुणाः तत्र प्रयत्नाच्च गुणाः इत्यत्र चकारेण इतोपि सप्तगुणाः समुच्छीयन्ते कणाद महर्षिभिः। ते च के गुरुत्वं द्रवत्वं स्नेहः संस्कारः धर्मः अधर्मः शब्दः इति इमे च सप्तगुणाः चकारेण समुच्चीयन्ते। तथा च अनेन षष्ठसूत्रेण सप्तविंशतिगुणाः अत्र प्रतिपाद्यन्ते। रूपरसगन्धस्पर्शाः संख्याः परिमाणानि पृथक्त्वं संयोग विभागौ परत्व अपरत्वे बुद्धयः सुख दुःखे इच्छाद्वेषौ प्रयत्नाच्च इति पुनः चकारेण सप्तगुणाः। ते च गुरुत्व द्रवत्व स्नेह संस्कार धर्म अधर्म शब्दाः आहत्य चतुर्विंशति गुणाः सन्ति इति महर्षिणा अत्र उद्देश्य सूत्रं गुणविषये एवं प्रतिपादितम्। इतः परं तत्र किमर्थं रूपरसगन्धस्पर्शाः इति केचन गुणाः समासेन उक्ताः, संख्याः परिमाणानि पृथक्त्वम् इति किमर्थम् असमासेन उक्तम्, संयोग विभागौ
इति किमर्थं समासेन उक्तं परत्व अपरत्वे इति पुनः समासेन किमर्थम् उक्तं बुद्धयः सुखदुःखे इच्छाद्वेषौ प्रयत्नाश्च गुणाः इति उपत्कार ग्रन्थे विचारः कृतः। तत्र एतद् वक्तुं शक्यते रूपरसगन्धस्पर्शाः इमे च गुणाः समानकालीनत्वघटितं सामानाधिकरण्यम् एतेषां चतुर्णां नियमेन भवति इति नास्ति। कुत्रचित् कुत्र इदानीं भवन्तः तत्र पृथिवी इति मास्तु पृथिव्यां तावत् सर्वेपि गुणाः भवन्ति। इदानीं जलं स्वीकुर्मश्चेत् जले तावत् रसः भवति, गन्धः नास्ति। एकस्मिन् काले तत्र सामानाधिकरण्यं नास्ति तयोः इति एवं रीत्या परस्परं समानकालीनत्वघटितं तत्र रूपरसगन्धस्पर्शानां सामानाधिकरण्यं नास्ति इति सूचनार्थम् एतेषां चतुर्णां समासेन कथनम्। संख्याः परिमाणानि पृथक्त्वम् एतेषां तावत् समानकालीनत्वघटित सामानाधिकरण्यम् अस्ति इति सूचनार्थम् असमासेन कथनम्। पुनः संयोगविभागौ इति अस्ति। अस्य च कर्मजन्यत्वप्रतिपादनार्थम् उभयोरपि कर्मजन्यत्वम् अस्ति इति प्रतिपादनार्थं समासेन अत्र कथनम्। परत्व अपरत्वयोः परस्परम् अन्योन्य आश्रय निरूपितत्वम् अस्ति। किं निरूपितं परत्वं किं निरूपितम् अपरत्वम् इति परव्यक्ति निरूपित अपरत्वम् अपरव्यक्ति निरूपित परत्वम् इति अस्ति इति कृत्वा परस्पर अन्योन्य निरूपितमस्ति इति कृत्वा अनयोः परत्वापरत्वयोः समासेन कथनम्। पुनः एतत् बुद्धिः इति अस्ति। बुद्धिः इति बुद्धयः इति पृथक् कथनं किमर्थम् इति चेत् सांख्यनये तत्र बुद्धिः इति ज्ञानम् इति न स्वीक्रियते। तद् निराकरणार्थं बुद्धयः इति अत्र उक्तं। सांख्यमते एकमात्र बुद्धिः इत्युक्तौ बुद्धिः महत्तत्वम् एकं तत्त्वं तत् इति उच्यते। तस्य निराकरणार्थं बुद्धयः नाम बुद्धिव्यक्तयः अनेकाः सन्ति इति सूचनार्थम् अत्र एतत् बुद्धयः इति पृथक् कथनम्। सुखदुःखे एतत् भोगत्वावच्छिन्नं भोगः स च भोगः शरीरे अवच्छेदकता संबंधेन जायते आत्मनि जायते। तर्हि एकस्मादेव आत्मनः सुखं दुःखं एतदुभयं जायते इति सूचनार्थं सुखदुःखे इति समासेन कथनम्। इच्छाद्वेषयोः द्वयोरपि प्रवृत्तिं प्रति अथवा निवृत्तिं प्रति कारणत्वमस्ति इति सूचनार्थं तत्र इच्छाद्वेषौ इति उक्तम्। तत्र प्रयत्नं प्रति कारणत्वं प्रयत्नः त्रिविधः प्रवृत्तिः निवृत्तिः जीवनयोनिः इति वर्तते। तथा च प्रयत्नं प्रति अनयोः द्वयोरपि कारणत्वमस्ति इति सूचनार्थं यत् इच्छाद्वेषौ इति समासेन अत्र उक्तम्। पुनश्च प्रयत्नाश्च इति वर्तते बहुवचनं दत्तम्। तत्र विशिद्ध निषिद्ध विषयक दशविधानामपि प्रयत्नानां तत्र पुण्यहेतुत्वं पापहेतुत्वम् अस्ति इति सूचनार्थं तत्र बहुवचनम् उक्तम्। आदौ तत्र रूपरसगन्धस्पर्शाः इति किञ्चित् समासेन किमर्थम् उक्तम् इति किञ्चित् हेतुः उक्त एव, परन्तु अत्र मिताक्षराकारेण अन्यदपि उच्यते।
इमे च चत्वारः पाकजाः भवन्ति इति सूचनार्थं तत्र समस्य एतान् गुणान् समस्य उक्ताः इति वा तत्र द्रष्टव्यम्। संख्याविषयेऽपि इत्थमेव समाधानान्तरमपि उच्यते। नित्यबहुत्वादौ विप्रतिपत्तिरिति तन्निराकरण सूचनार्थं बहुत्वेन अभिधानं तत्र संख्याः इति बहुवचनमस्ति। किमर्थम् इत्युक्तौ द्वित्वसंख्या अपि अस्ति बहुत्वसंख्या अपि अस्ति इति केचन तत्र अतिरिक्तसंख्या अस्ति न वा इत्यत्र विप्रतिपत्तिं दर्शयन्ति। तथाविध विप्रतिपत्तिं निराकर्तुं संख्याः इति बहुवचनम् उक्तम्। तर्हि सूत्रं किं फलितम् इत्युक्तौ रूपरसगन्धस्पर्शाः संख्याः परिमाणानि पृथक्त्वं संयोगविभागौ परत्व अपरत्वे बुद्धयः सुखदुःखे इच्छाद्वेषौ प्रयत्नाश्च गुणाः चकारेण इतोपि सप्तगुणाः समुच्चीयन्ते इति कृत्वा आहत्य 24 गुणाः अस्माकं वैशेषिकसम्मताः वर्तन्ते इति तु अत्र स्पष्टार्थः। एतदुपरि तत्र कर्म प्रतिपादकं सूत्रमस्ति। उत्क्षेपणम् अवक्षेपणम् आकुञ्चनं प्रसारणं गमनम् इति कर्माणि इति सूत्रं प्रतिपादितम्। उत्क्षेपणम् अवक्षेपणम् आकुञ्चनं प्रसारणं गमनम् इति विभज्यैव सूत्रकारेण पञ्च कर्माणि अत्र प्रतिपादितानि। तत्र अतिरिक्त कर्माणि भ्रमणादीनि तान्यपि सन्ति। कथं पञ्च एव भवद्भिः उच्यन्ते इति कश्चन प्रश्नः। भ्रमणमपि गमने अन्तर्भवति। अतिरिक्तं कर्म नास्ति, गमनलक्षणमेव इदं कर्म भवति इति अत्र प्रतिपादितम्। भ्रमणादेरपि गमन अन्तर्गतत्वात्। ततः परम् इमानि पञ्चकर्माणि सन्ति। तर्हि गमने एव अन्तर्भावः कर्तुं शक्यते खलु। पूर्वोक्त चतुर्णां क्षेपणम् अवक्षेपणम् आकुञ्चनं प्रसारणम् इति चतुर्णमपि कर्मणां गमने एव तत्र एतेषां कर्मणाम् अन्तर्भावः कर्तुं शक्यते खलु इति सत्यं कर्तुं शक्यते। परन्तु तत्र मुनिभिः तत्र उक्तमिति कृत्वा एवं कर्मणः पञ्चविधत्वव्यवहारः। वस्तुतः कर्म तु एकमेव इति वक्तुं शक्यते। तच्च कर्म किम् इत्युक्तौ गमनम् इत्येव वक्तुं शक्यते इति आशयः अत्र। तथापि कर्मणः पञ्चविधत्वव्यवहारः तत्र मुनिभिः कणादमुनिभिः उक्तमिति कृत्वा तथा व्यवहारः आश्रियते। वस्तुतः एकमेव कर्म इति तु सिद्धान्तः। उत्क्षेपणम् अवक्षेपणम् आकुञ्चनं प्रसारणं गमनमिति कर्माणि इति अत्र सप्तमं सूत्रं समाप्तम्। इतः परम् एतावत्पर्यन्तं द्रव्याणि कानि गुणाश्च के कर्माणि कानि इति विषये त्रयाणां पदार्थानाम् उद्देशस्वरूपं नाम्ना पदार्थसङ्कीर्तनम् उद्देशः इति उच्यते। तत्र द्रव्याणि कानि गुणाः के कर्माणि कानि इत्यादि विषये लघु किञ्चित् नाम्ना परिचयः दत्तः। इतः परं द्रव्यगुणकर्मणां साधर्म्यं किम् इति विचारः इतः परं क्रियते। अष्टमसूत्र आरभ्य तत् अनित्यं द्रव्यवत् कार्यं कारणं सामान्यविशेषवत् इति द्रव्यगुणकर्मणाम् अविशेषः इति अत्र सूत्रं पुनरेकवारं पठ्यते। तत् अनित्यं द्रव्यवत्
कार्यं कारणं सामान्य विशेषवत् द्रव्यगुण इति द्रव्यगुणकर्मणाम् अविशेषः। द्रव्यगुणकर्मणां त्रयाणां किं साधर्म्यम् इति विचारः। तत्त्वम्, अनित्यत्वं, द्रव्यवत्वं, कार्यत्वं, कारणत्वं, सामान्यवत्वं, विशेषवत्वम् इति सप्त अत्र साधर्म्यानि द्रव्यगुणकर्मणाम् उक्तानि। तत्र क्रमेण एकैकम् इदानीं पश्यामः। सत्त्वं नाम कोऽर्थः इति चेत् अत्र सूत्रे प्रतिपाद्यते। सूत्रव्याख्यानम् उपस्कारः अस्ति। तत्र उच्यते एवं सदाकार प्रत्यय व्यपदेश विषयत्वम्। तत् सत् सत् इति इदानीम् उदाहरणार्थं द्रव्यं सत्, गुणः सन्, कर्म सत् इति सदाकार व्यपदेश विषयत्वम्। तत् इति प्रतीति विषयत्वं तत्त्वम् इति उच्यते। तर्हि एतेषां त्रयाणाम् एव सत्त्व प्रतीतिर्भवति इति कृत्वा द्रव्यं सत्, गुणः सन्, कर्म सत् इति एतेषाम् एवं रीत्या द्रव्यगुणकर्मणाम् एव सत्त्वविषयक प्रतीतिर्भवति इति कृत्वा तर्हि द्रव्ये गुणे कर्मणि च सत्त्वम् अस्ति इति उच्यते। सत्त्वं नाम किम् इति चेत् जातिविशेषः सत्ता इति द्रव्यगुणकर्मसु काचित् जातिः अस्माभिः अङ्गीक्रियते। सत्ता इति जातिः इत्युक्तौ तादृश जातिविशेषवत्वं समवायसम्बन्धेन द्रव्ये गुणे कर्मणि एव भवति इति कृत्वा द्रव्यगुणकर्मणां तत्त्वम् उपपन्नम्। अत एव द्रव्यगुणकर्मणां किमिति व्यवहारः तत् इति व्यवहारः इति उच्यते। तथा च तत्त्वम् इति। अनन्तरम् अनित्यत्वम्। अनित्यत्वं नाम किम् इति चेत् ध्वंसप्रतियोगित्वम् अनित्यत्वम्। ध्वंसप्रतियोगित्वम् अनित्यत्वम्। इदानीं ध्वंसः एतेषां द्रव्यगुणकर्मणां भवति। सामान्यविशेषसमवायानां तावत् ध्वंसः नैव भवति। यतः सामान्यं वा विशेषो वा समवायो वा नित्यपदार्थः। अतः तेषां ध्वंसः तावत् नैव भवति। एतेषां केषां द्रव्यं गुणः कर्म। द्रव्यं स्वीक्रियतां घटपटादि द्रव्यं तस्य ध्वंसः भवति। गुणः स्वीक्रियतां रूपरसगन्धस्पर्शः स्वीक्रियन्तां तेषां ध्वंसः भवन्ति। पुनः कर्म तावत् अनित्यमेव। सर्वस्यापि कर्मणः ध्वंस एव भवति। तर्हि ध्वंसप्रतियोगित्वं द्रव्यगुणकर्मणां सम्भवति इति कृत्वा तत्र द्रव्यगुणकर्मणां ध्वंसप्रतियोगित्वरूपम् अनित्यत्वम् उपपन्नम् इति कृत्वा द्रव्यं गुणः कर्म इमानि त्रीणि अनित्यानि भवन्ति इति अनित्यत्वम् अपि अत्र उपपन्नं भवति। ततः परं द्रव्यवत् इति उच्यते। द्रव्यवत् इत्युक्तौ को अर्थः? द्रव्यं समवायिकारणतया अस्ति। द्रव्यं समवायिकारणतया अस्ति इति द्रव्यवत्। द्रव्ये गुणे कर्मणि च द्रव्यं भवति। कथं भवति इत्युक्तौ समवायिकारणविधया द्रव्यं भवति इति अर्थः। किं तात्पर्यम् इति चेत् एतेषां त्रयाणां द्रव्यगुणकर्मणां त्रयाणां समवायिकारणं द्रव्यमेव भवति इति अत्र सूच्यते। कथमिति एकैकम् उदाहरणं पश्यामः। भवद्भिः इदानीं कपालम् इति द्रव्यं स्वीक्रियताम्। तत् द्रव्यं
द्रव्यम् उत्पादयति, घटम् उत्पादयति। अतः द्रव्यं प्रति कपालं द्रव्यं समवायिकारणम् अस्ति। एवमेव परमाणुः स्वीक्रियतां द्रव्यं तत् द्वणुकादिरूपं द्रव्यम् उत्पादयति। एवमेव तन्तुः द्रव्यं स्वीक्रियतां तत्र पटात्मकं द्रव्यम् उत्पादयति। तथा च अनेन किम् आगतम् इत्युक्तौ द्रव्यं प्रति द्रव्यं समवायिकारणमस्ति। तथा च द्रव्ये द्रव्यमस्ति समवायिकारणविधया वर्तते इति कृत्वा अत्र द्रव्यवत् द्रव्यम् इति जातम्। नाम द्रव्य समवायिकारणकं द्रव्यम् इति अर्थः। द्रव्यं समवायिकारणं यस्य तत् यस्य द्रव्यस्य समवायिकारणं द्रव्यं तत् द्रव्यं द्रव्य समवायिकारणकम् इति अर्थः। एवमेव इत्थमेव गुणः अपि अस्माभिः चिन्तनीयः। रूपं वा रसः वा गन्धः वा स्पर्शो वा एकेऽपि वा गुणाः भवन्तु द्रव्ये एव समवायसम्बन्धेन जायन्ते। तथा च एतेषां गुणानां 24 गुणानां द्रव्यमेव समवायिकारणं भवति इति कृत्वा द्रव्यगुणकर्म गुणः अपि द्रव्यसमवायिकारणकः भवति। तथा च गुणे द्रव्यवत्वं समवायिकारणविधया भवितुमर्हति इति तात्पर्यम्। इत्थमेव कर्माणि सूत्रे निर्दिष्टानि यानि कर्माणि अथवा तदपेक्षया अतिरिक्तानि यानि कर्माणि ते तानि सर्वाण्यपि कर्माणि द्रव्ये एव समवायसम्बन्धेन जायन्ते। तथा च कर्मणामपि समवायिकारणं द्रव्यमेव इति कृत्वा आहत्य द्रव्यगुणकर्मणां द्रव्यवत्वं समवायिकारणविधया वर्तते इति तृतीयं यत् साधर्म्यमुक्तं तदपि अत्र उपपन्नम्। इतः परं कार्यम् इति उच्यते। कार्यं नाम पूर्वम् अनित्यत्वं नाम ध्वंसप्रतियोगित्वम् इति अर्थः वर्णितः। इदानीं कार्यं नाम प्रागभावप्रतियोगी कार्यं। कार्यं प्रागभावप्रतियोगी इति अन्नमृष्टवचनं। तथा च प्रागभावप्रतियोगित्वं कार्यत्वम्। एतादृशं कार्यत्वं तावत् द्रव्यगुणकर्मणां वर्तते। कुतः सामान्यविषयसमवायाः नित्याः भवन्ति इति कृत्वा तेषाम् उत्पत्तिर्नास्ति। द्रव्यगुणकर्मणाम् उत्पत्तिः दृश्यते। घटपटादीनां द्रव्याणाम् उत्पत्तिः दृश्यते। पुनः गुणानाम् उत्पत्तिः दृश्यते। कर्मणाम् उत्पत्तिरपि दृश्यते। तथा च एतेषां प्रागभावप्रतियोगित्वरूपं कार्यत्वम् अस्ति इति कृत्वा कार्यं द्रव्यगुणकर्माणि कार्याणि इति एवं कार्यत्वरूपं साधर्म्यं समानधर्मः द्रव्यगुणकर्मणां वर्तते इति अत्र प्रतिपादितम्। ततः परं कारणत्वं पूर्वमेव तत्र द्रव्यस्य विषये समवायिकारणत्वं तु स्पष्टतया उक्तम्। एवमेव गुणस्य असमवायिकारणत्वं कर्मणः अपि असमवायिकारणत्वम् अस्ति। कथमिति पश्यामः। कपालगतं रूपं घटगतं रूपम् उत्पादयति। एवमेव तन्तुगतं रूपं पटगतं रूपम् उत्पादयति। एवमेव इच्छा प्रयत्नम् उत्पादयति। द्वेषः निवृत्तिरूपं प्रयत्नम् उत्पादयति इति गुणाः अपि तत्र गुणान्तरम् आरभन्ते इति कृत्वा गुणं प्रति कारणत्वं गुणस्य वर्तते। एवमेव कर्मणः अपि संयोगविभागं प्रति कारणत्वम् अस्ति इति कृत्वा द्रव्याणि वा गुणाः वा कर्माणि वा तत्र कारणीभूतानि वर्तन्ते इति कृत्वा द्रव्यगुणकर्मणां कारणत्वम् अत्र साधर्म्यम् उक्तम्। अत्र सामान्यविशेषवत् इति उक्तम्। सामान्यविशेषवत् इत्युक्तौ अस्माभिः अत्र एकां व्यक्तिं स्वीकृत्य उपपादयामः। घटव्यक्तिं यदि वयं स्वीकुर्मः तत्र घटव्यक्तौ सामान्यमपि भवति विशेषोऽपि भवति। सामान्यं किमस्ति इति चेत् तत्र द्रव्यत्वं सत्ता पुनः पृथ्वीत्वं एतत् सर्वं सामान्यं घटे वर्तते।
पुनः विशेषोऽपि अस्ति, घटत्वं विशेषोऽपि अस्ति। तर्हि अनेन किं प्रतिपाद्यते इत्युक्तौ द्रव्ये सामान्यमपि वर्तते, विशेषोऽपि वर्तते। द्रव्ये किमस्ति? सत्ता वर्तते। द्रव्ये विद्यमानः विशेषः द्रव्यत्वम् इति प्रत्येकं द्रव्यं स्वीक्रियते चेदपि तमेव अस्माभिः उपपादनीयमस्ति। एवमेव गुणविषये किञ्चित् स्वीकुर्वन्तु, रूपं स्वीकुर्वन्तु। रूपे तावत् सत्ता वर्तते, गुणत्वमस्ति। रूपे एव विशेषोऽपि रूपत्वमपि अस्ति। अथवा एकं विशिष्य नीलरूपं स्वीक्रियते चेत् नीलरूपे गुणत्वं, सत्ता, रूपत्वं यत् सर्वं सामान्यं। नीलरूपे तद्व्यक्तित्वमिति असाधारणं किञ्चित् विशेषः अपि अस्ति। तथा च द्रव्यं वा भवतु, गुणः वा भवतु, कर्म वा भवतु, त्रिषु अपि सामान्यमपि भवति, विशेषोऽपि भवति इति अत्र तत् अनित्यं द्रव्यवत् कार्यं कारणं सामान्यवत् विशेषवत् इति आहत्य सप्त साधर्म्यानि अस्मिन् सूत्रे द्रव्यगुणकर्मणां भवन्ति इति अत्र प्रतिपादितं। सूत्रं पुनरेकवारं पठ्यते। तत् अनित्यं द्रव्यवत् कार्यं कारणं सामान्यविशेषवत् इति द्रव्यगुणकर्मणाम् अविशेषः इत्यस्य समानः धर्मः इति अर्थः, अथवा साधर्म्यम् इति वा अर्थः। तथा च एतावत्पर्यन्तम् अष्टमं सूत्रम् अत्र समाप्तम्। इतः परं नवमं सूत्रम् आरभ्यते। तद् अग्रिमकक्षायां वयं पश्यामः। अत्र स्थापयामि।